So I will share the screen. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. हरे कृष्ण प्रभु जी, प्रभु जी आर यू एबल टू हियर अस? Yeah, but I'm able to hear, but then it's like someone speaking from too far. नाउ प्रभु, You're speaking close to the mic, so I'm able to hear. ओके ओके, एनी बेटर प्रभु जी? Yeah, now it's better. Yes. ओके ओके Please start. प्रभु जी, टुडे आई हैव सुप्रजा माता जी एंड इंदु माता जी विद मी. जय जय. सो Three murtis together. Please go ahead. श्री परमात्मने नमः. श्रीमद् भगवद् गीता अथ षष्ठोऽध्यायः. श्री भगवान् उवाच, अनाश्रितः कर्म फलम् कार्यं कर्म करोति यः, स संन्यासी च योगी च, न निरग्निर्न चाक्रियः. यं संन्यासं इति प्राहुर् योगं तं विद्धि पाण्डव, न ह्यासं यस्य संकल्पो योगी भवति कश्चन. आरुरक्षो मुनेर्योगं कर्म कारणमुच्यते. योगारुद्धस्य तस्यैव शमः कारणमुच्यते. यदा हीनेन्द्रियार्थेषु न कर्म स्वनुषज्यते, सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते. उद्धरेदात्मनात्मानं नात्मानं अवशादये. आत्मैव ह्यात्मनो बन्धु आत्मैव रिपुरात्मनः. बन्धुरात्मात्मनस्तस्य येनात्मनात्मनार्जितः. अनात्मानस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्. जितात्मनः प्रशान्तस्य परमात्मा समाहितः. शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः. युक्त इत्युच्यते योगी समलोष्ट्राश्मकाञ्चन. सुहृदन्मित्रादिउदासीन मध्यस्थद्वेष्यबन्धुषु. साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते. योगी युञ्जीत सततम् आत्मानं रहसि स्थितः. एकाकीयत चित्तात्मा निराशिरपरिग्रहः. शुचौ देशे प्रतिष्ठाय स्थिरम् आसनमात्मनः. नात्युच्छ्रितं नातिनीचम् शैलाग्निकुशोत्तरम्. तत्रैकाग्रं मनः कृत्वा यतः चित्तेन्द्रियक्रियः. उपविश्यामशने युञ्जाद् योगमात्मा विशुद्धये. समं काय शिरो ग्रीवं धारयन्नचलं स्थिरः. सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चाणवलोकयन्.
प्रशांतात्मा विगतवीर ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चित्तो युक्त आसीत मत्परः युञ्जनेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाण परमां मत्सस्थामधिगच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्तम् अनश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते सदा यथा दीपो निवातस्थो नेङ्गते सोपमासृता योगिनो यत चित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तम् निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्यात्मनि तुष्यति सुखम् आद्यन्तिकं यत्तद् बुद्धिग्राह्यं मतीन्द्रियं वेति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःख संयोग वियोगं योग संगितं सनिश्चयेन योक्तव्यो योगो निर्भिन्न चेतसा संकल्प प्रभवान् कामांस् त्यक्त्वा सर्वानशेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरमेद् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चलति मनश्चञ्चलमस्थिरम् ततस्ततो नियम्यैतत् आत्मन्येव वशं नयेत् प्रशान्तमनसं हेनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतम् अकल्मषम् युञ्जनेवं सदात्मानम् योगी विगत कल्मषः सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानम् सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजति एकत्वमासितः सर्वदा वर्तमानोऽपि स योगी मयि वर्तते आत्मा उपम येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः तां येन मधुसूदन एतस्याहं न पश्यामि चञ्चलात्वा स्मितं स्थिराम्
चञ्चलं हि मनः कृष्ण प्रमाथी बलवद्दृढम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंयतात्मना योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुम् उपायतः अर्जुन उवाच यदयति श्रद्धया वेतो योगाचलितमानसः अप्राप्य योग संसिद्धिं तां गतिं कृष्ण गच्छति कच्छिन्नो भविभ्राश छिन्नाभ्रम् इव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पति एतन्मे संशयं कृष्ण चेतुम् अर्हस्य शेषतः वदन्यः संशयस्यास्य चेता नाभ्युपपद्यते श्रीभगवानुवाच पात नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समः शुचीनां श्रीमतां गेः योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरम् लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगम् लभते पौर्वदेहिकम् यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव प्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धस्ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समीयुक्ततमो मतः ॐ तत्सत्ति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः हरे कृष्णा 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 हरे हरे